आज आपकी किस्मत चमकने वाली है, क्योंकि इस कलिकाल के प्रत्यक्ष देवता सूर्य देव से विनती करने वाले भक्तों का किस्मत सूर्य की दिव्य रोशनी से हमेशा जगमगाता रहता है। भक्तों, सूर्य देव को प्रत्यक्ष देवता इसलिए कहा जाता है क्योंकि हम सूर्य देव को देख सकते हैं, लेकिन सिर्फ हम ही नहीं बल्कि सूर्य देव भी हमें देखते रहते हैं। इस पृथ्वी पर सभी प्राणियों को ऊर्जा प्रदान करने वाले सूर्य देव सभी प्राणियों पर अपनी नजरें बनाए रखते हैं और सभी प्राणियों को जरूरत के हिसाब से फल भी प्रदान करते हैं। भक्तों, नित्य दिन की गई सूर्य की आराधना से व्यक्ति सभी सुखों से परिपूर्ण रह सकता है। आज मैं सूर्य देव का जो मंत्र उच्चारण पाठ करने जा रहा हूँ, वो मंत्र वाकई में बहुत ही प्रभावशाली मंत्र है। भक्तों, इस मंत्र के प्रभाव से सभी कार्यों में मन लगेगा, तरक्की के रास्ते बनेंगे। यानी ये मंत्र आपकी किस्मत को चमकाने का कार्य करेगी। भक्तों, सिर्फ आप ध्यानपूर्वक इतना जरूर करें, सही कर्म करते रहें और जब भी मौका मिले नित्य दिन इस दिव्य मंत्र का एक माला जाप करें या मंत्र उच्चारण पाठ को सुनते समय सूर्य देव का ध्यान करते हुए सभी मनोकामनाओं को पूर्ण करने की विनती सूर्य देव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुनें। इस दिव्य मंत्र की साधना आज से ही शुरू करके देख लें। सूर्य देव आपकी किस्मत में खुशियां ही खुशियां भर देंगे। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छित फलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता सोवाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।
ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ ह्रीं गृणीः सूर्य आदित्यः क्लीं ॐ लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन् अस्तापनश्चैव शुचिः सप्ता स्ववाहनः गभस्ति हस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष अस्तवैष्टः सदा रविः ॐ ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। अगर आप इस लाभप्रद वीडियो से संतुष्ट हैं तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्य भगवान पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर मंत्र उच्चारण पाठ को पूरा जरूर सुनें। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।